व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागदेशात्। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्रः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। अद्य भ्रातृपुत्रौ स्वश्रीभ्याम् इति सूत्रस्य अवशिष्टं यत् भाष्यं तस्य पूर्वं व्याख्यानम् अनन्तरम् अन्येषां सूत्राणां व्याख्यानं भविष्यति। पूर्वदिने तावत् प्रतिपादितम् आसीत् यत् अत्र एतत् सूत्रं भ्रातृपुत्रसुहृद्भ्यां यदुक्तं वर्तते तत् एकं ज्ञापनं भवति यत्र ऊर्ध्वं प्रकृतेः स्यात् तल्लक्षण एक विशेषः तत्र एक विशेषः। प्रकृतेः ऊर्ध्वं न प्रकृतेः अनन्तरं यत्र तल्लक्षणः भवति तल्लक्षणकृत विशेषः यत्र भवति तत्रैव एकशेषः भवति। एतस्य ज्ञापनस्य किं प्रयोजनम् एतस्मिन् विषये प्रश्नः यदा सञ्जातः तदा उक्तः हंसश्च वर्टा च कच्छपश्च तुलिश्च ऋष्यश्च रोहिश्च अत्र एकशेषो न भवति यतोहि यत्र प्रकृतिकृतैव तल्लक्षणः वर्तते। प्रकृति ऊर्ध्वं तत्र प्रकृतेः ऊर्ध्वं तत्र तल्लक्षण एव विशेषः इति नास्ति, फलतः अत्र न भवति। एवमेव तत्र स्त्री पुंवच्च पुमान् स्त्रिया इति द्वयोः योगयोः अपि परिहारः भवति यावत् ब्रूयात् गोत्रं यूना, अर्थात् तत्र गोत्रकृत वृद्धो यूना इति सूत्रात् स्त्री पुंवच् इति सूत्रात् अत्र गोत्र संबंधी यून संबंधी यत्र विमर्शः भवति अर्थात् तत्कृत यत्र विशेषः तत्रैव अनयोः सूत्रयोः प्रवृत्तिर्भवति। पूर्वसूत्रे गोत्रस्य वृद्धं संज्ञा क्रियते। पूर्वसूत्रे अर्थात् पूर्वसूत्र पूर्वाचार्यैः गोत्रसंज्ञा विधायकं पूर्वाचार्याणां यत् सूत्रं तद्वर्तते अपत्यमन्तर्हितं वृद्धम्। अपत्यमन्तर्हितं वृद्धम् इति सूत्रं पूर्वाचार्यकृते व्याकरणे वर्तते। तत् अपत्यम् अन्तर्हितं यत् वर्तते तस्य वृद्धम् इति संज्ञा भवति। फलतः पौत्रप्रवृत्तेः अपत्यस्य वृद्धसंज्ञा भवति। अर्थात् मुख्यः यः जनः तस्यापि वृद्धसंज्ञा, तस्य यः अनन्तरापत्यं तस्यापि वृद्धसंज्ञा, तस्य च यः गोत्रापत्यं तस्यापि वृद्धसंज्ञा भवति। एवं रीत्या वृद्ध इति पदेन तत्र अपत्यप्रभृतीनां ग्रहणम् अपत्यानां ग्रहणं भवति। युव इति पदेन युवापत्यस्य जीवितवंशे युवा इति सूत्रेण यस्य युवसंज्ञा तस्य ग्रहणं भवति। फलतः तत्कृत विशेषः अर्थात् यु प्रत्ययकृत गोत्र प्रत्ययकृत यत्र विशेषः तत्रैव वृद्धयो यूनात् तल्लक्षणश्चेदे विशेषः इति सूत्रस्य प्रवृत्तिर्जायते। स्त्री पुंवच् इति सूत्रस्य च प्रवृत्तिर्जायते। एवं रूपं समाधानम् अत्र विहितम्। अत्र च पुमान् स्त्रिया इत्यत्र अत्र स्त्रीकृत विशेषः पुंकृत यत्र विशेषः तस्य ग्रहणं भवति। भ्रातृस्वश्रीभ्यां तु
पृथक् पृथक् एव तेषां सन्निपातः, अतः अत्र कश्चन विकल्पः नास्ति। तथापि अत्र कश्चन विचारः प्रवर्तते। कश्च विचारः? वस्तुतः भवन्तः जानन्ति एव, पूर्वम् उक्तमासीत्, सर्वोऽपि एकशेषविचारः भगवता भाष्यकारेण यथा कथञ्चित् प्रत्याख्यातः वर्तते, किन्तु प्रत्याख्यातस्यापि समाधानं भवति, अर्थात् सर्वाणि एतानि सूत्राणि प्रत्याख्यातानि सर्वथा न भवन्ति। यतोहि तन्त्रं मत्वा एतेषां प्रत्याख्यानं विहितं। नागेशप्रभृत्यापि तथैव आचरन्ति, स्वीकुर्वन्ति च। तथापि सर्वत्र तन्त्रेण व्यवहारः न भवितुमर्हति। यदि कृत्वा यत्र व्यक्तिशः व्यवहारः, तत्र तु तन्त्रस्य अप्रवृत्तेः सत्त्वात् तत्र एकशेषस्य आरम्भमाणता भवत्येव इति स्वीक्रियते। अतएव भगवता पाणिनिना एतानि सूत्राणि तथा विधानि रचितानि सन्ति इति मन्तव्यम्। एतद् भाष्यकारोऽपि स्वीकरोति। अतएव प्रत्याख्यानपक्षः पक्षान्तरे वर्तते, सिद्धान्तपक्षः स नास्ति स्वीकरणीयः। एवमपि भवितुमर्हति। तथापि तत्रूपेण लोकेऽपि तथा दृश्यते। अतः लोके तन्त्रेणापि प्रयोगः क्रियते, व्यक्तिशः अपि प्रयोगः क्रियते। व्यक्तिपक्षोऽपि वर्तते, जातिपक्षोऽपि वर्तते, तन्त्रपक्षोऽपि वर्तते। एते सर्वे पक्षाः लोके सन्ति। सर्वेषु तथा व्यवहारः प्रवर्तते। एकेनैव पक्षेण सर्वे व्यवहारः न भवितुमर्हन्ति कृत्वा प्रत्याख्यानपक्षोऽपि प्रत्याख्यातः भवति अनियारीत्या। अस्तु तावत्। अत्रापि एतस्मिन् सूत्रे विचार्यते असरूपाणां युवस्थविरस्त्रीपुंसानां विशेषस्यावक्षितत्वात् सामान्यस्य च विवक्षितत्वात् सिद्धम्। तात्पर्यं किम्? अत्र वृद्धसंज्ञकस्य, युवसंज्ञकस्य, स्त्रीत्वविशिष्टस्य, पुंस्त्वविशिष्टस्य एतेषां यः एकशेषः अत्र तल्लक्षणश्चेदेव विशेषः पुमान् स्त्रियः इत्यादौ तत्र प्रकृतिविषये कश्चन विशेषः अवस्थितः नास्ति। विशेषस्य अविवक्षितत्वात् सामान्यत्वं वर्तते। यश्च गार्ग्यः यश्च गार्ग्यायणः उभयत्र प्रकृतिः तत्र गार्ग्ये एव वर्तते। तत्र सामान्यत्वमस्ति। एवं पुमान् स्त्रियः या पुमान् या च स्त्री तत्रापि सामान्यं विवक्षितं भवति। अतः भाष्यकारः एतस्य आर्थिकस्य विचारं विदधाति। असरूपाणां युवस्थिरस्त्रीपुंसानां विशेषश्च अविवक्षितः सामान्यं च विवक्षितम्। विशेषः अर्थात प्रकृतिगत कश्चन विशेषः विवक्षितः, सामान्यं विवक्षितं प्रकृतिकृत सामान्यं विवक्षितं वर्तते। तर्हि विशेषस्य अविवक्षितत्वात् सामान्यस्य विवक्षितत्वात् अत्र स्वरूपाणाम् एकशेष विवक्षितो इति सूत्रेणैव एतेषु स्थलेषु एकशेषः भवितुमर्हति। एतानि सूत्राणि आवश्यकानि न सन्ति, अर्थात् एतेषां तत्र प्रत्याख्यानं भवति इति तत्र एकः पक्षः विचारितः। एतस्मिन् विषये कैयटः किं कथयति? कैयटोऽपि तावत् द्रष्टव्यः। कैयटः कथयति गर्गस्यापत्यं सामान्यं वृद्धयूनो विवक्षितं सिद्धम् एकशब्दत्वम्। अर्थात् अनन्तरापत्यं वा भवतु, गोत्रापत्यं वा भवतु, एवापत्यं भवतु, आप्यत्य सामान्यं सर्वत्र वर्तते इति सामान्यरूपेण स्थितिः भवति। आरभ्यमाणेऽपि एकशेषे गार्ग्यौ इति विशेषः नावधार्यते।
अर्थात तत्र आरभ्यमाणेपि एकशेषे गार्ग्य इत्यत्र कश्चन विशेषः न निश्चीयते। किं वृद्ध युवानो प्रक्रान्तौ, अत्र वृद्ध युवानो प्रक्रान्तौ उत वृद्धौ, अर्थात यदा गार्ग्यौ इति शब्दः प्रयुज्यते तो गार्ग्यौ इति पदेन गार्गद्वयस्य ग्रहणं वा वृद्ध युवयोर्ग्रहणं वा वृद्ध यूनोः ग्रहणं वा एतस्य ज्ञानं न भवति प्रकरणं विना। प्रकरणाद्यपेक्षे विशेषावसाये सामान्योपक्रमे, अर्थात बिना प्रकरणम एतस्य तथा ज्ञानं न भवितुमर्हति। सामान्योपक्रमे तर्हि तथैव विशेषः अवशिष्यते। अतः यदा सामान्येनैव कार्यं भवति तदा एतस्य ज्ञानम् एकशेष विधानं स्वरूपाणाम् इत्येव सूत्रेण स्यात्। तदर्थम् एतस्य वृद्धो यूना तलक्षणश्चेदेव विशेषः इति सूत्रस्य पुमान् स्त्रियः विवाह सूत्रस्य आवश्यकता नास्ति। चेदुच्यते तर्हि अत्र द्वन्द्वः स्यात्, किन्तु गार्ग्यगार्ग्याणौ एवं रूपेण कुत्रापि द्वन्द्व घटितस्य प्रयोगस्य दर्शनं न भवति कुत्रापि शास्त्रेषु काव्येषु। तेन किं जायते, यतो हि एवं भूतेषु अस्थिरेषु द्वन्द्वः भवत्येव नहि। अत्र चेत् भवति तर्हि प्रयोगोऽपि दृश्येत, प्रयोगः न दृश्यते, अतः एतेषाम् अनभिधानमेव मन्तव्यम् इति कृत्वा कथयति। द्वन्द्वोऽपि गार्ग्यगार्ग्याणौ इति अनभिधानात् न भविष्यति। स्त्रीपुंसयोरपि मृगक्षीरवत् जातिमात्रविवक्षायां ब्राह्मणौ इत्यादि प्रयोगसिद्धि। अत्र यथा मृगक्षीरवत् जातिमात्रविवक्षा, जातिमात्रस्य विवक्षा चेत् क्रियते तो ब्राह्मणी च ब्राह्मणश्च, अत्र ब्राह्मणौ इति भवति। तर्हि अत्र स्त्रीपुरुषयोरपि मृगक्षीरवत् अत्रापि तत्र जातिमात्र विवक्षा, केवलं जातेः विवक्षा क्रियते। ब्राह्मणत्व जाति विशिष्ट, ब्राह्मणत्व जाति विशिष्ट स्त्री भवति पुरुषो पूर्व। जाति सामान्यात् एवं मृग इत्यत्रापि मृगी इत्यत्रापि मृगी च इति मृगौ, अत्रापि तत्र मृगत्व जाति विशिष्टत्वम् उभयत्र वर्तते, मृगेपि वर्तते मृग्यामपि वर्तते, परन्तु अत्रापि एकशेषः भवितुमर्हेत्। अतः एतत् सूत्रस्य एतदर्थम् आवश्यकता नास्ति इति। अत्र एकः पक्षः प्रत्याख्यानपक्षः उपस्थापितः। एतस्मिन् विषये तत्र आक्षेपः भवति, पुमान् स्त्रियः हि कस्मान् न भवति, ब्राह्मणवत्सा च ब्राह्मणी वत्सश्च, ब्राह्मणवत्सा च ब्राह्मणी वत्सश्च। अत्र एकः शब्दः स्त्रीलिङ्गः, एकश्च पुल्लिङ्गः। ब्राह्मणवत्सा इति शब्दः स्त्रीलिङ्गः, ब्राह्मणी वत्सः इति शब्दः पुल्लिङ्गः। अतः अत्र पुमान् स्त्रियः इति सूत्रेण अत्र एकशेषः भवति। कथं न भवति, अत्रोच्यते ब्राह्मणवत्सा ब्राह्मणी वत्सयोर्लिङ्गस्य विभक्तिपरस्य विशेषावाचकत्वात् अनेकशेषः, अर्थात् न एकशेषः इत्यर्थः। किं तात्पर्यम् एतस्य वार्तिकस्य? पूर्वं भाष्यं द्रष्टव्यम्। भाष्यकारः व्याख्याति ब्राह्मणवत्सा ब्राह्मणी वत्सयोर्लिङ्गस्य अविभक्तिपरस्य विशेषवाचकत्वात् एकशेषः न भवति। अर्थात् अविभक्तिपरस्य लिङ्गस्य अविभक्तिपरस्य, अत्र लिङ्गं विभक्तिपरे किमपि विशेषः न दृश्यते। ब्राह्मण वत्सा इत्यस्य सर्वत्र एकः एव प्रयोगः, ब्राह्मणी वत्सा इत्यत्रापि तस्यापि तथैव प्रयोगः। अत्र विभक्तिपर लिङ्गस्य अविभक्तिपरस्य विशेषवाचकत्वात् अविभक्तिपरस्य विशेषवाचकत्वात्
अर्थात विभक्तौ परे तत्र विभक्तौ परायां किंचित् विशेषवाचकत्वं नास्ति, केवलं अभिभक्ति परे तस्य विशेषवाचकत्वं दृश्यते। अतः एकशेषः अत्र न भविष्यति, यतोहि तल्लक्षणश्चेदेव विशेषः इति अयं शब्दः सर्वत्र अनुवर्तते। पुमानिश्रिय इत्यत्रापि वृद्धो यूना तल्लक्षणश्चेदेव विशेषः इति सूत्रात् तल्लक्षणश्चेदेव विशेषः इति शब्दः तत्र अनुवर्तते। एवमेव स्वरूपाणाम् एकशेष विभक्तो इति सूत्रेण तत्र एकशेष शब्दः एक विभक्तौ शब्दः एते अनयोरपि शब्दयोः तत्र उत्तरसूत्रेषु अनुवृत्तिर् जायते। एक शेष इत्यत्र सर्वत्र अनुवृत्ति, एक विभक्तो इत्यस्यापि अनुवृत्तिर्भवति सर्वत्र। फलतः अत्रापि यत्र लिंगं विभक्ति परमेव विशेषवाचकम्, अत्र टापि सति ब्राह्मणवत्सा इति शब्दः तत्र विभक्तौ परे अविभक्तौ तत्र परे तत्र वैशिष्ट्यं तस्य न दृश्यते। अविभक्ति परे एव तस्य पूर्वं वैशिष्ट्यं टाप रूपं वैशिष्ट्यं तत्र दृश्यते। अतः तत्र यत्र लिंग पर विभक्ति परमे विशेषवाद, अर्थात लिंगम यत्र विभक्ति परम, अर्थात विभक्ति परे यत्र लिंग कृत विषय वैरूप्यम किमपि दृश्यते तत्रैव एकशेषः भवति। नात्र लिंगम विभक्ति परमे विशेषवाचकम्, येषु स्थलेषु लिंगम विभक्ति परमे विशेषवाचकं नास्ति, विभक्तिं विनैव तत्र वैशिष्ट्यं तस्य विशेषकृतं लिंगकृत विशेषः तत्र दृश्यते। फलतः अत्र एकशेषः न भवति। पुनः अत्र आक्षेपः भवति, यदि तर्हि यत्र लिंगम विभक्ति परमेव विशेषवाचकं तत्र एकशेषः भवति, इह न प्राप्नोति कारकश्च कारिका च कारकम्। कारकश्च कारिका च अत्र पुमानिश्रिय इति सूत्रेण एकशेषः भवति, तेन कारकौ इति भवति। किन्तु अत्र यदा इत्थम् उच्यते यत्र लिंगं विभक्ति परमे विशेषवाचकं तत्र एकशेषः भवति। अत्र लिंगं विभक्ति परमे विशेषवाचकं नास्ति, अर्थात अत्र लिंगकृत वैरूप्यम अत्र नास्ति, अपितु इत्थकृत वैरूप्यम दृश्यते। टापि सति तत्र प्रत्यास्थात् धातु विधापुसुपः इति सूत्रेण इत्थे सति कारिका इति निष्पद्यते। तेन इत्थकृतं वैरूप्यम अत्र वर्तते कारिका इत्यत्र। लिंगकृतं वैरूप्यम विभक्ति परे नास्ति। फलतः अत्र लिंगकृत वैरूप्यस्य अभावात् अत्र एकशेषः न भविष्यति। यथा इत्थमुच्यते न यत्र लिंगं विभक्ति परमे विशेषवाचकं किं तर्हि इत्त्वमपि, अर्थात इत्त्वमपि तत्र वर्तते, तद्व्यतिरिक्तम् इत्थस्य सत्त्वात् अत्र एकशेषः न भविष्यति इति विचारः प्रवर्तते। अत्र एतस्य समाधानं भाष्यकारः प्रस्तौति। कथं पुनरिदं ज्ञायते शब्दो वा स्त्री तल्लक्षणस्येदेव विशेष इति आहुषित अर्थो या स्त्रीलिंग स्त्री तल्लक्षणस्येदेव विशेष इति। एते पक्षाः पूर्वमपि विचारिताः सन्ति, अधुनापि विचार्यन्ते। अत्र पक्षद्वयं भगवता भाष्यकारेण अत्र उपस्थाप्यते। एकः पक्षः अत्र वर्तते पुमानिस्त्रिय इति सूत्रस्य कृते एव, शब्दो यः स्त्री तल्लक्षणश्चेदेव विशेषः इति पक्षः, अथवा अर्थो या स्त्री तल्लक्षणश्चेदेव विशेषः। अर्थात अत्र पुमान स्त्रियात्र स्त्री शब्देन स्त्रीलिंगः शब्दः ग्राह्यः, स्त्रीलिंगम अर्थः ग्राह्यः, स्त्री शब्दो वा ग्राह्यः इति त्रयः पक्षाः पूर्वोत्थापिताः।
तत्र स्त्री शब्द विषये तत्र स्त्री इति शब्दस्य विषये कस्यचित् विशेषस्य अथवा सूत्रस्य सार्थक्यस्य अभावात् सः पक्षः तत्र त्यक्तः। अतएव पक्षद्वयम् अत्र स्थापितम्। अर्थात् तत्र स्त्रीलिङ्गस्य शब्दस्य ग्रहणं स्त्रीपदेन अथवा स्त्र्यर्थस्य ग्रहणं कस्य ग्रहणम् इति पक्षः अत्र उत्थापितः भगवता भाष्यकारेण। अतएव उच्यते शब्दो वा या स्त्री तल्लक्षणस्येदे विशेषः आहुषित अर्थो या स्त्री तल्लक्षणस्येदे विशेषः। अत्र प्रश्नः यदा एवं विकल्परूप स्थापितः तदा स्वयमेव तत्र यः प्रतिपक्षी स कथयति भवतु नाम पक्षद्वयम् प्रत्येकं पक्षे कः विशेषः किञ्चातः इति भाष्यस्य इति तात्पर्यम्। अर्थात् पक्षद्वयं भवता उपस्थापितं तर्हि प्रथमे पक्षे कः दोषः कश्च गुणः, द्वितीये पक्षे च कः दोषः कश्च गुणः एवं रूपेण इति मत्वा किञ्चातः। अतः प्रथमः पक्षः शब्दो वा स्त्रीलिङ्गः इति तल्लक्षणस्येदे विशेषः इति पक्षमादाय अत्र विचारः क्रियते। यदि विज्ञायते शब्दो या स्त्री तल्लक्षणस्येदे विशेषः, अर्थात् या स्त्रीलिंग शब्दः स्त्रीलिंगकृत यत्र विशेषार्थात् वैरूप्यं दृश्यते तत्रैव एक शेषस्य प्रवृत्तिर्भवति। तदा एतत् सिद्धं भविष्यति कारकश्च कारिका च। यतो हि स्त्रीलिंगे कारिका शब्दे कापादिकाय कृते सति कारिका इति शब्दः सिद्ध्यति। स्त्रीलिंगं मत्वैव तत्र प्रत्यासात्कापुविदर्शुभः इत्यादि सूत्रेण इत्यस्य विधानात् अत्र कारकश्च कारिका इति स्त्रीलक्षणस्येदे विशेषः इति मत्वा अत्र एक शेषः भवति कारको इति पुमानि स्त्रियः इति सूत्रेण। किन्तु यत्र तथाकृत वैशिष्ट्यं नास्ति तत्र एतत् सूत्रस्य प्रवृत्तिर्न भविष्यति। क्व यथा गोमाश्च गोमती च इति गोमन्तौ, तो गोमान च गोमती च अत्र गो शब्दात्मतु प्रत्यय कृते सति विभूतस्य सूत्रेण ङीपि सति तत्र स्त्रीदिवसां गोमती इति सिद्ध्यति। पुल् तत् पुंस्त्वे तत्र पुमान् इति भवति गोमान् इति भवति। अत्र स्त्रीलिंग कृत वैशिष्ट्यं विभक्ति परे नास्ति। अत्र विभक्त्युत्पत्ते प्रागेव तत्र ङि प्रत्ययः भवति इति कृत्वा गोवति इति रूपं संप्रजायते। स्त्रीलिंग कृत यद् वैशिष्ट्यं वर्तते तद् विभक्ति विधानात् पूर्वेव तद् वैरूप्यं भवति, विभक्त्यनन्तरं तथा नास्ति। कारिका इत्यत्र तु विभक्ति परे तथा भवति इति कृत्वा तादृशं तत्र स्वरूपं तिष्ठति। फलतः अत्र गोमाश्च गोमिति च इत्यत्र एकशेषः न भविष्यति इति प्रश्नः। अथ विज्ञायते अर्थो या स्त्रीलक्षणस्येदे विशेषः, तर्हि स्त्रीकृत वैशिष्ट्यम् अत्र गोमती इत्यत्र वर्तते। स्त्रीलिंग स्त्र्यर्थस्य तत्र सत्वात् गोमाश्च गोमती च इत्यत्र सिद्ध्यति। किन्तु कारकश्च कारिका च इत्यत्र केवलं स्त्रीलिंग केवलं स्त्र्यर्थकृत वैशिष्ट्यं नास्ति, अपितु इत्कृतमपि वैशिष्ट्यं वर्तते। फलतः व्यतिरिक्तस्य तल्लक्षणस्य च तत्र सत्वात् अत्र एकशेषः न भविष्यति। अतः कारकश्च कारिका च इत्यत्र न भविष्यति। एवं उभयथापि पक्षद्वय स्वीकारेपि पटुश्च पट्टी च इति पटु इत्यत्रापि न भविष्यति। पटुश्च इति पुल्लिङ्गः, पट्टी च इति स्त्रीलिङ्गः। अत्र किमस्ति? यतो हि अत्र न च स्त्रीकृत वैशिष्ट्यं केवलं वर्तते,
अपितु यणकृत अपि वैशिष्ट्यं वर्तते। तच्च यण् स्त्रीर्थस्यापि ग्रहणं न विदधाति, स्त्री प्रत्ययस्यापि ग्रहणं न विदधाति। स्वातन्त्र्येण यत्र इकः अचिपरे यणः प्रवृत्तिर्भवति इति कृत्वा तस्य वैरिक्तस्य तत्र सत्त्वात् अर्थपक्षेऽपि पटु इत्यत्र एकशेषस्य अनापत्तिः स्यात्। स्त्री प्रत्यय ग्रहण विषयेऽपि तत्र अत्र एकशेषस्य अनापत्तिः स्यात्। अतः पक्षद्वयेऽपि दोषः। तेन किं करणीयमत्र एतस्य विषये भाष्यकारः कथयति, एवं तर्हि नैवं विज्ञायते शब्दो या स्त्रीतलक्षणस्येदे विशेषः इति नाप्यर्थो या स्त्रीतलक्षणस्येदे विशेषः इति। अर्थात् अयमपि पक्षः त्यज्यते शब्दो या स्त्रीतलक्षणस्येदे विशेषः। अर्थात् यह शब्दः स्त्रीलिङ्गः तत् स्त्रीलिङ्गकृत यद् वैशिष्ट्यं तस्यैव ग्रहणम् अयं पक्षः नाश्रीयते। अर्थात् यह शब्दः तत्र स्त्र्यर्थबोधकः तत्कृत यत्र वैशिष्ट्यं तस्यापि तल्लक्षणश्चेदे विशेषः अयं पक्षः तत्र न स्वीक्रियते। तर्हि किं क्रियते, किं स्वीक्रियते? शब्दार्थौ या स्त्री सद्भावेन तल्लक्षणश्चेदे विशेषः। अर्थात् यह शब्दः स्त्र्यर्थस्य बोधकः, यश्च शब्दः स्त्रीलिङ्गः, उभयकृत यत्र वैशिष्ट्यं दृश्यते, क्वचित् अर्थकृत वैशिष्ट्यं, क्वचित् प्रत्ययकृत वैशिष्ट्यम्, एवं रूपेण यत्र तादृशः लक्षणः विशेषः आश्रियते तत्रैव पुमान् स्त्रियः इति सूत्रेण एकशेषस्य आपत्तिर्भवति, अन्यत्र न भवति। एवं एतस्य समाधानं पश्यन्तु। तावत् पूर्वं गोमाञ्च गोमती च अत्र स्त्र्यर्थकृत वैशिष्ट्यं यतो स्त्रीत्वविवक्षायाम् अत्र उक्तस्य सूत्रेण ङि प्रत्ययः भवति। एवं कारकश्च कारिका च अत्र स्त्री प्रत्ययम् आदैव प्रत्ययस्थात्कात् पूर्वविदासुपः इति सूत्रेण इत्थं भवति इति कृत्वा अत्रापि शब्दकृत वैशिष्ट्यं। गोमान् गोमती च इत्यत्र गोमती इत्यत्र अर्थकृत वैशिष्ट्यं। तो यदा शब्दार्थो यस्तलक्षणस्येदे विशेषः इति स्वीक्रियते तर्हि उभयत्रापि दोषः न भवति। पट्वी इत्यत्र पटुश्च पट्वी च इति पटु, अत्रापि पुमान् स्त्री इत्यनेन एकशेषः, अत्रापि आपत्तेः वारणं भवति। यतोहि अत्र यत् यण् तदा ङीबभावे तत्र यणः प्रवृत्तिः अत्र न भवितुमर्हति। अतः तत्र परम्परा साक्षात् तत्र स्त्रीत्वं तस्य तत्र तल्लक्षणस्य विशेषः इति पक्षे न भवति, किन्तु परम्परया तथा भवितुमर्हति कृत्वा तस्यापि क्रोडीकरणम् अनेन भवितुमर्हति। फलतः त्रिषु स्थलेपि दोषः न भवति, एवं स्वीकारे। अतः एतस्य सम्यक् व्याख्यानं कैयटः विदधाति। नात्र यौगपद्येन उभयोर्ग्रहणं, शब्दार्थौ अत्र यौगपद्येन ग्रहणं न भवति। शब्दार्थौ या स्त्री सद्भावेन तल्लक्षणश्चेदे विशेषः अत्र शब्दार्थौ युगपत् तत्र निमित्तं न भवति इत्यर्थः। यौगपद्येन उभयोर्न ग्रहणं कथं? तत्र अनियमः पूर्वं प्रदर्शितः भवति, अनियमस्तनेन प्रदर्श्यते। तेन किं क्रियते? तेन क्वचित् शब्दस्त्रीकृत विशेष परिग्रहः, अर्थात् स्त्री प्रत्ययान्तेन यत्र वैलक्षण्यं दृश्यते तत्कृत विशेष परिग्रहः, क्वचित् अर्थकृत अर्थ स्त्रीकृत विशेषाश्रयणं, यथा गोमान् गोमती च इत्यत्र। पट्टीत्यत्र च भवति इकारः यणादेशस्य निमित्तम्। इकारः अत्र ओतो गुणायत सूत्रेण विहितः ङीष् इत्यस्य इकारः, तत्र
निमित्तं भवति। निमित्त अस्मिन् विषये यद्यपि साक्षात् तत्र अच्त्वेन तस्य अस्तस्य तत्र ग्रहणात् साक्षात् निमित्तता तथा न भवति। अतएव अत्र कैयटोपि कथयति तद्भावित्वात् अर्थोपि पारंपर्येण भवत्येव। यतोहि यदा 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 स्त्री स्त्र्यर्थः विवक्षितः भवति तदैव पठिते शब्देन वो तो गुणवचनाति सूत्रेण अत्र ङीष् भवति। अनन्तरमे तादृशं ङीष् तत्र ईकारम् आदाय अत्र यण् क्रियते। फलतः पारंपर्येण निमित्तता अत्र भवति। यदेव कैयटः कथयति पारंपर्येण भवत्येव निमित्तम् इत्त्वयणादेशयोः। कारिका इत्यत्र इत्त्वं पारंपर्येण निमित्तं भवति। पट्टु इत्यत्र यणादेशस्य तत्र स्त्रीत्वं निमित्तं भवति इति कृत्वा त्रिषु स्थलेषुपि सर्वत्र दोषस्य परिहारः अस्मिन् पक्षे भवति इत्यर्थः। नागेश भट्टः अत्र नात्रयौपद्येन इत्यस्य विषये कथयति यौपद्यग्रहणे तु उभयनिमित्तकस्य कापि अभावेन सूत्रासङ्गतिरेव स्यात्। किमर्थम् उभयोर् तत्र यौपद्येन ग्रहणं भवति? सूत्रासङ्गतिः भवति। यतोहि ये दोषाः पूर्वत्थापिताः तत्र उभयत्रापि दोषः स्यात्। यतोहि अत्र गोमाश्च गोमिति च इत्यत्रापि शब्दार्थ उभयकृतवैशिष्ट्यं नास्ति। कारकश्च कारिका च इत्यत्रापि उभयकृतवैशिष्ट्यं नास्ति। पटुश्च पट्टि च इत्यत्रापि उभयकृतवैशिष्ट्यं नास्ति। फलतः पुमान् स्त्रिया इति सूत्रस्य सर्वथा असङ्गतिः स्यात्। अतएव अयं पक्षः स्पष्टतया कैयटेन प्रतिपादितः। तत्र अव्याप्ति दोषस्य परिहारः सञ्जातः। अधुना अतिव्याप्तिः दोषः। एवं च कृत्वा इहापि प्राप्तिः ब्राह्मणवत्सा च ब्राह्मणी वत्सश्च। अत्रापि अर्थकृत विशेषः वर्तते। अर्थकृत विशिष्टस्य अत्र सत्त्वात् वान् स्त्रिया इति सूत्रेण अत्र एकशेषः कथं न भवति इति प्रश्नः। एतस्य समाधानं भगवान् भाष्यकारः विदधाति। एवं तर्हि इदम् इह व्यपदेश्यं सदाचार्यो न व्यपदिशति। एवं तर्हि इदं व्यपदेश्यं। व्यपदेश्यं न तत्र विशेषेण व्यवहरणीयम्। यत् सदाचार्यो न व्यपदिशति न व्यपदिशति। विशिष्टं न व्यपदिशतीत्यर्थः। एवं तर्हि विस्पष्टं न व्यपदिशति अर्थात स्पष्टं व्यपदिशत्यर्थः। सूत्रोपात्त एव अयम् अर्थः येन नात्र न भवतीत्येकशेषः इति एतस्य तात्पर्यं कैयटः कथयति। तात्पर्यं किम् एतस्य? अत्र उच्यते तत् इत्यनुवर्तते। तत् इत्यनेन प्रकृतौ स्त्री पुंसौ प्रतिनिर्दिश्येते। कौच प्रकृतौ प्रधाने प्रधाने या शब्द स्त्री प्रधानम या अर्थ स्त्री तस्य ग्रहण भवति। तद् इत्यनेन इत्यस्य अर्थलक्षणश्चेदे विशेषः इत्यत्र तत् इत्यस्य अनुवृत्तिः भवति। फलतः अत्र तद् इत्यनेन प्रकृतौ स्त्री पुंसौ प्रतिनिर्दिश्यते। तो स्त्री पुंसौ प्रकृतौ प्रतिनिर्दिश्यते। कौच प्रकृतौ प्रधाने प्रधानत्वेन विवक्षितम्। अर्थात प्रधानम या शब्द स्त्री अर्थात प्राधान्येन यत्र स्त्री प्रत्यांतस्य ग्रहणं भवति अथवा प्राधान्येन यत्र स्त्र्यर्थस्य ग्रहणं भवति तत्रैव पुमान् स्त्री इति सूत्रस्य प्रवृत्तिर्भवति। तत्रैव एकशेषः भवति। तर्हि
अत्र किमस्ति ब्राह्मणवत्सा च ब्राह्मणी वत्सश्च। अत्र ब्राह्मणवत्सा इत्यत्र ब्राह्मणवत्सा शब्दः स्त्रीलिङ्गः, ब्राह्मणी वत्सा इति शब्दः पुल्लिङ्गः। अत्र किमस्ति? अत्र एतस्मिन् विषये अत्र कथितं वर्तते। कैयटः अत्र कथयति इह अप्रधानकृतोऽपि एकशेषाभावः। अत्र अप्रधानकृतः अपि एकशेषः न भवति। कथं? स च प्रधानयोरेव भवति इति प्रधान स्त्री पुंसकृतो विशेषः। अत्र प्रधान स्त्री कृत पुंसयो विशेषः नास्ति। यतोहि अत्र ब्राह्मणवत्सः शब्दः, ब्राह्मणी वत्सः शब्दः अत्र सामान्येनैव तथा प्रयोगः तत् सर्वत्र भवति, विशेषेण तथा व्यवहारः न भवति इति कृत्वा स्त्रीकृत वैशिष्ट्यस्य अधिकस्य असत्वात् अर्थकृत अपि वैशिष्ट्यस्य अभावात् अत्र एकशेषः न भवति। अतएव अत्र कथयति इह अप्रधानकृतोऽपि एकशेषः भवति। प्रधानकृत अपि तिनेन प्रधानकृतोऽपि एकशेषः भवति। एवं एतस्य विधानं तत्र कैयटः कथयति। फलतः अत्र दोषः नास्ति। अनेन किम् आयातम्? एतेन विवेचनेन अर्थात यत्र शब्दकृत अर्थात स्त्री प्रत्ययान्त कृत कश्चन विशेषः दृश्यते, तत्रैव एकशेषः पुमान् स्त्रियः इति शब्दस्य। क्वचिच्च स्त्र्यर्थग्रहणेन यत्र भवति तत्रापि एकशेषः भवति। एवं रूपेण प्रधानतया यत्र स्त्र्यर्थः विवक्षितः भवति, स्त्रीलिङ्गः विवक्षितः भवति, तत्र यत्र सामान्य विवक्षितः भवति तत्र एकशेषः न भवति। एवं रीत्या अत्र एकशेषविषये विचारः भगवता भाष्यकारेण कृतः। फलतः अनेन विचारेण अत्र दोषः न भवति। यद्यपि एषः विषयः पुमान् स्त्रियः इति सूत्रे एव तत्र विचारणीयः आसीत्, किन्तु भगवता भाष्यकारेण भ्रातृपुत्रो स्वश्रुतपुत्रभ्याम् इति सूत्रे इमं विचारं किमर्थं प्रस्तुतवान् इत्यपि कश्चन प्रश्नः भवितुमर्हति। तस्य तात्पर्यम् इत्थं वर्तते यत् पुमान् स्त्रियः इतः पूर्वं तत्र वृद्धेयो न त्रक्षस्येदे विशेषः स्त्री पुंवच्च एतस्यानन्तरं पुमान् स्त्रियः एतेषां समेषामपि सूत्राणां ये विचाराः ते सर्वेपि क्वचित् सामान्यत्वेन स्वीक्रियन्ते। अतः समेषाम् उपसंहाररूपेण भ्रातृपुत्रो स्वश्रुतपुत्रभ्याम् इति सूत्रे विचारः भगवता भाष्यकारेण कृतः। यत्र च क्वचित् विशेषरूपेण विचारणम् आसीत् तत्सर्वमपि अत्र उपसंहारेण भगवता भाष्यकारेण अत्र उक्तम्। अतएव अत्र उपसंहारत्वेन अयं विचारः संजातः। अधुना अपरं सूत्रं वर्तते यस्य प्रयोगोऽपि प्रायः बहुत्र क्रियते। तत्सूत्रमस्ति नपुंसकमनपुंसकैनैकवच्चास्यान्यतरस्य। एतस्य सूत्रस्य किं तात्पर्यं, किञ्च एतत् सूत्रं विदधाति तावत् विचारणीयम्। एतत् सूत्रं कथयति अक्लीवेन सहोक्तौ क्लीवं शिष्यते तच्च वा एकवत् स्यात् तल्लक्षणश्चेदे विशेषः। तात्पर्यं नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्याम् इति सूत्रे वृद्ध्यो यूनात् तल्लक्षणश्चेदे विशेषः इति सूत्रात् तल्लक्षणश्चेदे विशेषः इत्यंशस्य अनुवृत्तिर्भवति। स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण
एक शेष एक विभक्तु इति भाग से अति अनुवृत्तिर्भवति। अतएव अक्लीवेन सहोक्तौ क्लीवम नपुंसकम अनपुंसकेन, तो अनपुंसकेन सह उक्तौ नपुंसकम शिष्यते। एक शेषा इत्यनेन तत्र भवति विचारः। तच्च एकवत् स्यात्, तच्च वा एकवत् स्यात्, तल्लक्षणश्च तल्लक्षण एव विशेषः, अर्थात तत्र नपुंसक कृतम पुंस्तु कृतम तत्र वैशिष्ट्यं भवेत्, तदैव एतस्य सूत्रस्य प्रवृत्तिर्भवति। अनपुंसक कृतम एवं तत्र अनपुंसक इत्यनेन तत्र स्त्रीत्वस्यापि ग्रहणं पुंस्त्वस्यापि ग्रहणम् इति, क्षम्यताम्। अतः तत्र अनपुंसकेन सह उक्तौ नपुंसकम शिष्यते, अर्थात यत् स्त्री प्रत्ययान्तः शब्दः यश्च पुल्लिङ्गः शब्दः सह तेन सह चेत् तत्र नपुंसक लिंगस्य शब्दस्य कथनं भवति, तस्मिन् शवे नपुंसक लिंगः यः शब्दः सः शिष्यते, तच्च एकवत् भवति। एक भवति अर्थात एकत्वमेव तत्र भवति। नपुंसकम् अस्त्येव, अतः नपुंसकम् एकवचनान्तं पदं तद्भवति इत्यर्थः। यदा अत्र प्रयोगः तत्र दत्तः वर्तते, शुक्लः पटः, शुक्ला शाटी, शुक्लं वस्त्रं, तत् इदं शुक्लम्। यतोहि एकवत् भावः विकल्पेन भवति, अतः तानि इमानि शुक्लानि, तो शुक्लं तदिदं शुक्लं तानि इमानि शुक्लानि। अनेन ज्ञायते अत्र एक शेषः नित्यं किन्तु एकवत् भावः अनित्यम्। तेन इदं शुक्लम् इत्यपि भवति, इमानि शुक्लानि इत्यपि भवति। एवं रूपेण सूत्रस्य सामान्यः विचारः जायते। अत्र विचारः भवति तत्र भाष्यकारः अत्र किमपि नूतनं विचारं न प्रस्तौति। प्रारम्भत एव कथयति अयं योगः शक्यः अवक्तुम्। एतस्य योगस्य आरम्भस्य आवश्यकता एव नास्ति। कथं तत्र एतेषु स्थलेषु एकशेष विधानम् एकवद्भावश्च कथं सिद्ध्येत तदुच्यते। आक्षेपः भवति शुक्लश्च कम्बलः शुक्लं च वस्त्रं तदिदं शुक्लं, तो ते इमे शुक्ले शुक्लश्च कम्बलः शुक्ला च बृहतिका शुक्लं च वस्त्रं तदिदं शुक्लं तानि इमानि शुक्लानि एवं भूताः प्रयोगाः ये सन्ति तेषां प्रयोगाणां सिद्धि कथं स्यात् इति प्रश्नः। एतस्य समाधानं भाष्यकारः प्रस्तौति। प्रधाने कार्य संप्रत्ययात् शेषः। किं तात्पर्यम् एतस्य? प्रधाने कार्य संप्रत्ययात् शेषः, शेषो भविष्यति। यतोहि प्रधाने कार्यस्य परिज्ञानं क्रियते, तेन तथा शेषः भवति। किं च प्रधानं? प्रधानं किं भवति? अर्थात प्रधानस्य एक शेषः भवति। तात्पर्यं किम्? अत्र शुक्लश्च शुक्ला च शुक्लं च इति विग्रहे स्वरूपाणाम् एक शेष एक विभक्ति सूत्रेणैव एक शेषः स्यात्। प्रधानं भवति नपुंसकं, तो फलतः अत्र नपुंसकलिङ्गस्य तत्र नपुंसकलिङ्गस्य अत्र अवशिष्टं भवेत्, अर्थात् शेष नपुंसकलिङ्गः अत्र शिष्टः स्यात्।
तेन स्वयमेव एतत् शुक्लम इति भवेत् एकत्व विवक्षायाम् अर्थात जात्या तत्र एकत्वं भवति फलतः अत्र एकवचनं स्यात् यदा तत्र व्यक्तिपक्षः स्वीक्रियते तदा तानि इमानि शुक्लानि इति रूपं स्यात् फलतः तदर्थम् एतत् सूत्रं नारम्भणीयम् इति प्रश्नस्य आशयः प्रधाने कार्यसम्प्रत्यात् शेषः भविष्यति किञ्च प्रधानं नपुंसकं प्रश्नः भवति नपुंसकं कथं तत्र प्रधानं भवति अतः प्रश्नः भवति तथा कथं पुनर्ज्ञायते नपुंसकं प्रधानमिति नपुंसकं प्रधानं भवति तत्र किं प्रमाणमित्यर्थः उच्यते एवं हि दृश्यते लोके अनिर्ज्ञातेऽर्थे गुणसन्देहे च नपुंसकलिङ्गं प्रयुज्यते किं जातमित्युच्यते द्वयं चैव हि जायते तात्पर्यं किम् तत्र ज्ञानं द्विविधं भवति निर्विकल्पकं सविकल्पकं तत्र सामान्यं यज्ञानं पूर्वं भवति किंचित विशेषण विशिष्टं यज्ञानं न भवति तर्हि पूर्वं निर्विकल्पं ज्ञानं यत् कथ्यते तत्र सामान्य ज्ञानेन सामान्या एव प्रतीतिर्भवति किमिदं किं जातम् एवं रूपेण नपुंसकलिङ्गस्यैव प्रयोगः सर्वत्र विवक्षितः भवति तेन कथं तत्र नपुंसकलिङ्गस्यैव प्रयोगः तत्र भवति किं कारणं सामान्य नपुंसकमिति सर्वे कथ्यन्ते एव अर्थात प्रधानतया पूर्वं नपुंसकलिङ्गमेव प्राप्तं भवति इति कृत्वा नपुंसकलिङ्गमेव वशिष्ठं स्यात् तस्यैव शेषः स्यात् तदर्थं सूत्रम् अनावश्यकम् इति शेषः एवं दृश्यते लोके अनिर्ज्ञातार्थे गुणसन्देहः कदा भवति प्रारम्भिक ज्ञाने तत्र श्वेतो वा पाण्डुरो वा वर्णः इति एवं रूपेण कश्चन सन्देहः भवति तदा सामान्येन तत्र ज्ञानं गुणसन्देहः अतएव गुणसन्देहः नपुंसकलिङ्गं प्रयुज्यते किं जातमित्युच्यते कः जातः का जाता एवं रूपेण प्रयोगः न भवति द्वयं चैव हि जायते तत्र सामान्येन स्वरूपं किं भवति लोके इयं स्त्री अयं पुमान् वा इति प्रतीतिर्भवति तथा विदूरे अव्यक्तरूपं दृष्ट्वा विदूरे अर्थात यत्र दृष्टिः तत्र विशेषण विशिष्टस्य ज्ञाने असमर्थ भवति इत्यर्थः अतएव तत्र भ्रमविषये दूरात् यदा दृश्यते स्थाणुर्वा पुरुषो वा इति प्रतीतिर्भवति तथैव अत्रापि ज्ञेयम् विदूरे अव्यक्तरूपं दृष्ट्वा वक्तारो भवन्ति महिषी रूपमिव ब्राह्मणी रूपमेव एवं प्रधाने कार्यसम्प्रत्ययात् नपुंसकस्य शेषः भविष्यति यथात्र महिषी रूपम् इव दृश्यते ब्राह्मणी रूपम् एव दृश्यते एवं रूपेण तत्र महिषी रूपमिव दृश्यते ब्राह्मणी रूपम् एतस्य किं तात्पर्यम् अर्थात काचन एवं भूता स्त्री या विविधैः आभूषणैः विशिष्टा दूरात् दृश्यते महिषी अर्थात राजमहिषी किंतु तस्याः स्वरूपम् अत्यैव सौम्यं यथा ब्राह्मणीनां भवति तथैव शान्तस्वरूपं न तु चाञ्चल्यस्वरूपं दृश्यते तदा ब्राह्मणी रूपमेव एवं रूपेण निश्चयनं भवति महिषी रूपमेव सन्देहः भ्रमः भ्रमः तथा भवति सन्देहो वा भवति ब्राह्मणी रूपमेव एवं तत्र ज्ञानं भवति विशिष्टज्ञानं भवति अतः प्रधाने कार्यसम्प्रत्ययात् नपुंसकस्य शेषः भविष्यति स्वयमेव फलतः एवं भूतेषु अस्थयेषु स्वरूपाणां शेषैवत्व इत्यनेनैव सूत्रेण अत्र एकः शेषः स्यात् नपुंसकम् अनपुंसकेनैव चास्य न तरस्याम् इति सूत्रस्य आवश्यकता नास्ति इति प्रतीयते
फलतः तच्चापि सूत्रं प्रत्याख्यातं वर्तते। फलतः एवं भूतेषु स्थलेषु कथं प्रतीतिः स्यात् तदा तादृशमेव स्वरूपम् अवगेयं यत् तंत्रेण तथा उच्चारण। तो तंत्रेण तथा उच्चारण सत्वात् तेनैव तथा ज्ञानं स्यात् तदर्थम् एतानि सर्वाणि सूत्राणि आरम्भणीयानि इति तावत् प्रत्याख्यानपक्षः। एतस्मिन् विषये तत्र यः प्रत्याख्यानपक्षं नाङ्गीकरोति सः कथयति, भाष्यकारः तत्पक्षमादाय वदति, इदं तर्हि प्रयोजनम् एकवच्चास्यान्यतरस्यामिति वक्ष्यामि। भवतु नाम एकशेषस्य आवश्यकता नास्ति, किन्तु एकवत् भावः भवतु विकल्पेन। एकवत् भाव विधानार्थम् एतत् सूत्रम् आवश्यकम्, तदर्थम् एतत् सूत्रं स्यात्। उच्यते एतदपि नास्ति प्रयोजनम्, तथा प्रयोजनं नास्ति। यथा पूर्वम् अस्माभिः उक्तमासीत् यत् तन्त्रमादाय तथा व्याख्यानं भवतः। भाष्यकारः कथयति जातिपक्षमादाय तथा प्रयोगः। आकृतिवाचित्वात् एकवचनम्, आकृतिवाचित्वात् एकवचनं भविष्यति। यदा द्रव्याभिधानं तदा द्विवचन बहुवचने भविष्यतः। द्रव्यविधानं न व्यक्तिविधानम्, अर्थात् व्यक्तिपक्षमादाय तत्र द्विवचनस्य प्रयोगः बहुवचनस्य प्रयोगः, जातिपक्षमादाय एकवचनस्य प्रयोगः। फलतः न तु जातिपक्षे न तु व्यक्तिपक्षे एतत् सूत्रम् आवश्यकं नास्ति। एवं रूपेण एतत् सूत्रस्य भगवता भाष्यकारेण प्रत्याख्यानं कृतम्। प्रश्नः उदेति किं वस्तुतः एतत् सूत्रस्य व्याख्यानं भवति वा न वा भवति? किन्तु अत्र किञ्चित् विचार्यते। भाष्यदृष्ट्या सामान्येन विशेषेण न, यतोहि सामान्येनैव भाष्यकारः सर्वे तत्र तत्तत् सूत्राणां प्रत्याख्यानं विदधाति। विशेषरूपेण प्रत्याख्यानं न वाञ्छति भाष्यकारः। एतस्य विचारः पूर्वमेव अस्माभिः कृतः वर्तते। लणिति सूत्र तत्र विचारविषये समये तत्र सः विचारः यूट्यूब् मध्ये वर्तते। तद्भिः सर्वैः तत्र श्रोतव्यः सः विचारः। अधुना किञ्चित् विचार्यते। एतत् सूत्रं यदा तन्त्रपक्षः न स्वीक्रियते तस्मिन् विषयेऽपि एकशेषः स्यात्, तत्र तादृशः प्रयोगः भवेन्नाम तदर्थम् एतानि सर्वाणि एकशेषबोधकानि सूत्राणि आवश्यकानि वर्तन्ते। अपि च तत्र यथा अत्र भाष्यकारः कथयति एकवच्चासन्नतरस्याम् इत्यस्य अपि कृते एतत् सूत्रम् अनावश्यकं वर्तते। आकृतिवाचित्वात् एकवचनं भविष्यति, द्रव्यविधानं तदा द्विवचन बहुवचने भविष्यतः। किन्तु यः केवलं व्यक्तिपक्षवादी वर्तते तन्मतेऽपि एकवचनस्य प्रयोगस्य आपत्ति कथं स्यात् इति प्रश्नः। यतोहि यः जातिवादी सः तस्य मतेऽपि तत्र बहुवचनस्य द्विवचनस्य प्रयोगस्य आपत्ति स्यात्। यश्च व्यक्तिवादी तन्मते एकवचनस्य प्रयोगस्य अनापत्तिः स्यात्। उभयोः समाधानं कथं स्यात्? अत्रापि पक्षद्वयम्। एकः पक्षः तत्र व्यक्तिवादिनः मते एतस्य सूत्रस्य आवश्यकता वर्तते। व्यक्तिवादी मते तत्र एकवचनस्यापि प्रयोगः शुक्लम् इत्यपि प्रयोगः भवेत्, तदर्थम् एतत् सूत्रम् आवश्यकं वर्तते। यश्च व्यक्तिविशिष्ट तत्र जातिविशिष्ट व्यक्तिवादी वर्तते तन्मतेऽपि एतत् सूत्रम् आवश्यकं वर्तते। फलतः व्यक्तिपक्षे यत्र तन्त्रस्य प्रयोगः अनावश्यकः भवति तत्र पक्षे, यतोहि केवलं तन्त्रेण सर्वत्रोच्चारणं न सम्भवं वर्तते। व्यवहारे तथा दृश्यते। कदाचित् व्यक्तिपक्षोऽपि अङ्गीक्रियते, कदाचित्
जातिपक्षोऽपि अङ्गीक्रियते कदाचित् तन्त्रेण उच्चारणं भवति या तन्त्रं स्वीकरोति तन्मतेऽपि आवृत्तिः स्वीक्रियते आवृत्तिपक्षः व्यक्तिपक्षं विना न सम्भवम् फलतः एतत्सर्वं विचार्यैव एतानि सूत्राणि तत्तत् प्रयोगसाधनाय भगवता पाणिनिना उपदिष्टानि सन्ति एतत्सर्वं भगवान् भाष्यकारोऽपि स्वीकरोति अतएव कस्मिन् पक्षे एतेषां सूत्राणां प्रत्याख्यानं भवितुमर्हति कस्मिन् पक्षे न सम्भवं तत्र प्रत्याख्यानं सम्भवं नास्ति अयं विचारः प्रवर्तितः किन्तु कस्मिन् पक्षे एतानि सूत्राणि आवश्यकानि इति पक्षः सर्वत्र नोद्घाट्यते भगवता भाष्यकारेण कथं यतोहि लण् इति सूत्रे पूर्वमेव तथा व्याख्यानम् एतैः विहितं तद्व्याख्यानं वारं तत्र न क्रियते केवलं द्वितीयः पक्षः प्रत्याख्यानपक्षः कथं भवितुमर्हति स एव सर्वत्र प्रदर्शितः अतएव तत्र अध्येतृषु तादृशा भ्रमः भवति यत् एतानि सूत्राणि भगवता भाष्यकारेण प्रत्याख्यातानि सन्ति एतेषाम् आवश्यकता नास्ति किन्तु सिद्धान्ततया एतानि सर्वाणि सूत्राणि आवश्यकानि सन्ति एतस्य विचारः तथा भाष्याध्ययनेन स्वयमेव प्रतीयते इत्येव उक्तः सर्वान् तत्र विद्वज्जनान् प्रणम्य अथ च ये अन्येऽपि श्रोतारः तेभ्यो सर्वेभ्योऽपि नमः विधाय अधुना विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।